नापि करिष्यति भगवान् अपि न करोति तथापि भगवदीय बलवृद्धि स विग्रह संभविष्यति इति व्याकुलता। अयं दोष तदवगच्छेत् यदि भगवान् प्रसन्नो भवेत् तदेव विचारयति कथं मृजामीति स हि देवोपासक इति तस्य प्रायश्चिते सत्मतिः रजपापम् अच्युतस्य सर्वथा नित्यधर्मस्य अवश्यं भावि नरके हेतुभूत अपराधस्य कृतत्वात् तत्प्रसादेव तदवगमयति प्रसिद्धेव अच्युत कथमिति विचारयति। अतः वाक्येन अपकीर्ति जाता अधुना क्रिया कथं कीर्ति भविष्यति तदा किं कृत्येति। मास्तु वा कीर्ति जनो लोक यथा न सपेत सापि हेतु वाग्दोष एव मम न तु अन्य इति स्वदोषानुवदति अदीर्घदर्शनमिति स्यमन्त इष्टमनिष्टं वा भविष्यति दीर्घदर्शनं कर्तव्यं तन्न कृतमिति सात्विको दोष तथापि हेतु क्षुद्रमिति। अल्पोऽहं राजस महान्तो हि गंभीरा भवन्ति किंच प्रथम वाक्ये उल्लङ्घनमेव मम दोष पतित तदहेतुरूपमिति। एवं दोषते क प्रतिकारिति चिन्तयां क्रियमाणायां निमित्तभूतो मनिरेव देह इति तस्य स्फुरितम्। यदा सूर्य न मनिदेय अपितु देयत्वात् कन्येव देयति तर्हि उभयं देयं तथा सति भगवान् अपि सन्तुष्टो लोकापि न वाच्यं वदिष्यति इति निश्चित स अध्यायवसायमः दास्ये दुहितरमिति तस्मै प्रसिद्धाय सर्वथा ग्रहीष्यति इति अत्र हेतु श्रीरत्नमिति। अतः जाम्बवान् कायिकापराधं कृत्वापि मणिं दुहितरं च दत्त्वा कुतार्थो जात एवं अहमपि भविष्यामीति अभिप्रायेण रत्नमेव च इति। ननु अन्य भक्ति मार्गानुसारे उपाय कथं न क्रियते तत्र उपायोऽयं समीचीनिति। व्यवहारे अस्मिन् अर्थे अयमेव उपायः समीचीनः अन्यथा तस्य शान्ति न भविष्यति। स्वस्य अर्धदुर्बुद्धिः भवेदेवं यदि भगवान् मणिग्रहणीयात् सर्वथा प्रपन्नता च न कर्तेति। न केवलम् एवं विचारितवान् किन्तु कृतवान् इति एवं व्यवसित इति। बुद्धेव न तु कश्चित् पुष्ट शुभां शोभनरूपान् विवाहे समानंकृता स्वयं ग्रहे नीत्वा दोष परिहाराय कृष्णाय सदानंदरूपाय उपजहार। हेतु आश्चर्य कथमेव कृतवान् इति ततो भगवान् एकं गृहीतवान् एकं न इत्यादाभ्याम् ततः सत्यभामायाम् इति सत्यमेव भासयति सत्यभामा कान्तिरूपा च यद्यपि तेन निवेदनमेव कृतं तथापि स्वयं अया विधि उपेमे अनता अन्यास्मै देवा पतिष्यति तदहेतु बहुभिः याचितामिति साहि पूर्व अन्यास्मै संदिग्धा प्रतिश्रुता अतो विवादास्पदमेव यथा विधेयं विवाह कर्तुमुचितः किंच गुणापि तस्या सन्ति इत्याशीलेति। शील अंतःकरण धर्म इंद्रियाणां वा क्रियारूपं रूपं शरीरस्य उदर्या अंतःकरणस्य एवं उत्कृष्टे गुणे अन्विताम् एवं गृहीत्वा द्वितीयं प्रत्याचष्टे भगवान् आहि ईश्वरत्वान् न तस्सन्निहो अगशिष्टो नायो वक्तुं शक्यः न मनिं प्रतिच्छायामः इति विवाहे तु अहमेव प्रयोजक मनो तो सर्वम् अवमतिम् अपेक्षत इति अतएव वयमिति वचनम् नोपेति परीक्षित संबोधनम् भगवान् आयति वाक्ये सम्बन्धते न तु भगवदुक्तम् राजानो तथा वदन्ति इति ज्ञापनाय किंच द्वयं समर्पितम् तत एकं मम अस्तु एकं तु तव अस्ति तव अस्ति इति तदहेतु देवभक्तस्येति अन्यथा सूर्यक्रोधं करिष्यति इति भावः तथापि निवेदितं कथं त्यजन्त इति आशंक्या वयं च फलभागिनेति मणिफलम् अस्माकमपि भविष्यति स्वशुरस्य धनसम्पत्तौ जानाते भोक्ता भवति इति चकारात् कच्चित् समुचितः सत्ताजितस्तु स्व आत्मानं समुच्चिनोति इति प्रत्ययो भगवत् अभिप्रायस्तु कुरः तस्मै पूर्वं तेन कन्या प्रतिश्रुता उभय ग्रहणेन तस्य दुःखं भविष्यति भक्तहितं भक्तिमार्गश्च सत्यं कर्तुं तथा उक्तवान् इति अर्थः। इति भागवतसुमदीनां श्रीमद्लक्ष्मणभट्टात्मजां वल्लभीचितायां दशम स्कंद विवरणेन उत्तरार्धे सप्तमाध्याय विवरणम्। अष्टमो अध्याय
निरोधो मान रूपो अत्र शब्द भी निरूपित मे रूपस्य तावद्भि प्रमे बल उच्यते अवकारेषु भक्तेषु तथा साधनेषु च फलप्रकरणम् एतेन तादृक् निरूपते काम फलम् यथा पूर्वम् कोदस्ततः फलम् राजसानां विशेषेण जयस्तत्र परिच्छति हरिधर्मैश्वर्यिणां बलवदेन यादवी जयो निरूपते लोके निरोधात्मा हि राजस तथा अष्टमे तथा अध्याये कृष्ण इच्छाद जयस्त्रिदा सत्राजी च धनवा च अक्रूरस्य जितास्य पूर्वाध्यायान्ते भगवता मणिं न गृहीत इति उक्तं तस्य फलमत्र निरूप्यते देवान्तरकृता बुद्धि जीवन्तं निरोधयितुं च न प्रयच्छन्ति इति निरोधाधिकारी अपि सत्राजीन् स्वदेहं परित्यज्य मणिद्वारा भक्ति स्थित संसारे भगवत्पाद रूपेषु वाराणस्यादेषु निरुद्ध इति उच्यते तदा प्रथमं तस्य पूर्वदेहत्यागार्थं प्रस्तावनमः विज्ञात अर्थोऽपि द्रव्यम् विद्यमाने भगवती भगवद्धर्माणां प्रयोजकत्वान् न स्यादिति लोका च दुष्टा अन्यथा कल्पयिष्यन्ति इति भगवान् द्वारकां परित्यज्य हस्तिनापुरं गतो बलभद्रस्य ईर्यते नहि पाण्डव वैरेषु भगवान् भक्तानां विधिमुखेन हितं कुर्वाण किं गच्छति नहि मुख्येषु गतेषु तत्सम्बन्धेषु दुःखितेषु गमनं कुलाचारो भवति सर्वं ज्ञात्वा गत इति आशंक्या विज्ञातार्थोऽपि विशेषेण ज्ञात लाक्षाग्रहात् यथा पाण्डवा निर्गता यथा वा एकचक्रे गता ततश्च ब्राह्मणवेषेण भिक्षावृत्त्या च यथा तिष्ठन्ति यथा वा पञ्चपुत्रा काचित् सबरी लाक्षाग्रे दग्धा तद्भ्रमाद् लोका पाण्डवा कुन्ती च दग्धेति वदन्ति इदं प्रमेयम् अर्थः विज्ञात अर्थेनेति अनथा कौरवस्य सन्देहो स्यात् यदि भगवान् न गच्छेत् भगवतेव अन्यत्र स्थापिता इति अतो अज्ञानकर्तव्यम् अन्यथा पाण्डवनाशार्थं पुनर्यत्नं कुर्युः अतो भगवान् गोविन्द सताम् इन्द्रो रक्षक अथ पाण्डव रक्षार्थं अदग्धानाम् आकर्य अदग्धान् इति मुख्यो अर्थः अथ पाण्डवा पितृपुत्राः मातृपुत्रा एव दग्धा भवन्ति कुन्तीं च दग्धां श्रुत्वा कुल्यकरणे कुलधर्म रक्षणार्थं बन्धुषु मूर्तेषु अवशिष्टानां तत्सम्बन्धिनां दर्शनार्थं दुरस्था गच्छन्ति इति अनेन तेषामपि निरोधार्थं भगवान् गत इति सूच्यते करोन् हस्तिनापुरं केवले भगवती कस्यचित् सन्देहो अपि भवेत् बलभद्रसहितो न भवति इति स रामेति उक्तम् गतयो सम्प्रश्नमा भीष्ममिति च नूपो धृतराष्ट्र तया सात्विक राजस्तामस श्री ब्रह्मा त्रिभ्राणाश्च शोकश्च प्रत्येकम् उपागम्य हा कष्टमिति उच्यतु एतादृशं वचनम् आश्चर्यमिति हेतुरुक्तम् यदर्थम् एतद् उक्तं तदा लब्ध तद् अन्तरमिति चतुर्भि अक्रूर द्वारकायाम् अवेक्षक दिवसे न्यायकर्ता धर्माधिकारी कुतवर्मा तो रात्रावेक्षक कोटिवारक इति प्रसिद्ध शतधनवा तो साहसी असाध्य साधक तयोर आज्ञाकर्ता स चौर्येण सर्वं कर्तुं समर्थ तयोपि यादवा भगवती विद्यमाने बलभद्रेव अन्यायां कर्तुम् असमर्था भगवती ग्रामान्तरे गते एतद् अन्तरं छिद्रं लब्ध्वा राजनीति तथा परिज्ञानात् सम्बोधनम् शतधनवानां वक्ष्यमाणम् ऊचतुः तयोर्वाक्यमः मणि कस्मान् न गृह्यदिति सपाद श्लोकेन न केवलं मणिमात्रं ग्राह्यं मान्योऽपि यो अस्मभ्यमिति भगवत अपराध करणात् मणिग्राहिणीं भगवत मणिरीति न हेतुर्वक्तव्यम् भगवत अतः सुरो अयमिति मारण हेतुर्वक्तव्यो अवश्यं तेन कन्यारत्नं देयत्वेन प्रतिज्ञातु तदभावे रत्नरत्नं वा तस्मात् ग्राह्यम् अस्मान् निन्दित्वा एते न वराः समीचीना इति भगवते दत्तवान् तथा निन्दायाम् अवश्यं मान्य क्षत्रिय धर्मपरे भगवते च दत्तवान् इति गुप्ततया मान्य यथा भगवता याचितं मणिं भगवते अदत्त्वा भ्राते दत्तवान् तथा स मणि भ्राता हीनम् अस्ति इति स्वीयेन विपातित एवं कन्यादान प्रसंगेन सखियोऽपि मणि भगवता तस्मिन् दत्त इति स मणि सत्राजित कस्मात् हेतु भात्रम् अन्वव्यात् अपि तु अनुगमनम् एव उचितम् सत्यभामा मणि च तुल्यो वा याचने अस्मान्